गीतैः समलङ्कृता रसवती आकाशवाणी प्रिया। कं नो कर्षति माननीयमनुजं गीर्वाणवाणी प्रियम्। स्वागतम् अभिनन्दनं च अत्र भवतां संस्कृतानुरागिणां श्रोतॄणाम् आकाशवाण्याः संस्कृतसाप्ताहिकी कार्यक्रमस्य अस्मिन् अङ्के। पुनः नवरात्रिपर्वणश्च शुभकामनाः। अहम् अस्मि कार्यक्रमस्य उद्घोषिका साधना शर्मा। प्रियाः बान्धवाः, यथोक्तम् धर्म जिज्ञासमानानां प्रमाणं प्रथमं श्रुतिः, द्वितीयं धर्मशास्त्रं तु तृतीयं लोकसंग्रहः। इमं विषयम् एव प्रकाशयति मम सहयोगी पुनीत त्रिपाठी सुभाषिताञ्चे। न धर्मशास्त्रं पठतीति कारणम् न चापि वेदाध्ययनं दुरात्मनः स्वभाव एवात्र तथातिरिच्यते यथा प्रकृत्या मधुरं गवाम्पयः। अर्थात धर्मशास्त्र के पढ़ने या वेदाध्ययन करने से दुष्टात्मा साधु स्वभाव नहीं हो जाता। जिसका जो स्वभाव है वही प्रबल है। जैसे गाय का दूध स्वभाव से ही मीठा होता है। सत्यम निगदितम स्वभावः अपरिवर्तनीयः। ज्ञानं च तन्मनुष्याणां जन्तोर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक्। भोः भक्ताः श्रोतारः, प्रसंगांशे श्रावयति अस्माकं सहयोगी नरेन्द्र दत्त सेमवालः भगवत्याः देव्याः स्तुतिम्। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् देव्या युधोर्जितसुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परेशाम्। प्रातर्नमामि महिषा सुरचण्डमुण्डा शुम्भासुरप्रमुखदैत्यविनाशदक्षाम् ब्रह्मेन्द्ररुद्रमुनिमोहनशीललीलाम् चण्डीं समस्तसुरमूर्तिमनेकरूपाम्। अहो मधुरा अस्ति इयं स्तुतिः। संसार बन्धन हेतुभूतायाः स्तुतिः श्रुता। इदानीं संसारस्य वार्तां श्रावयति अस्माकं सहयोगिनी सुषमा शर्मा साप्ताहिकी वार्तायाम्।
प्रमोद महाजन कौशल विकास केन्द्राणां शुभारम्भः विहितवान् प्रधानमन्त्रिणः नरेन्द्र मोदिनः करकमलैः माध्यमेन। एतेन सहैव 11,500 केन्द्राणि अपि समुद्घाटितानि सन्ति। रघुवरदासः ओडिशा राज्यस्य राज्यपालः चितः। इन्द्रसेना रेड्डी नल्लू च त्रिपुरा राज्यस्य राज्यपालः नियुक्तोऽस्ति। देशात् वामपन्थी उग्रवाद विचाराणि उत्पाटयितुम् आदिवासिनः महत्वपूर्ण भूमिकां निर्वाहयिष्यन्ति इति प्रतिपादितम् अमित शाहेन। उत्तर रेलवे विभागेन 34 पूजा विशिष्ट इति नामधेय रेलयानानि सम्प्रवर्तयितुं निर्णयो एकः अभिसंस्तुतः। ICC इति क्रिकेट विश्व चषक प्रतिस्पर्धायां पुणे नगरे भारतदेशः बांग्लादेशं सम्मुखीकृतम्। राष्ट्रपतिः द्रौपदी मुर्मू वर्या बिहार राज्यस्य यात्रावधौ महात्मा गांधी केन्द्रीय विश्वविद्यालये पश्चिम चम्पारण क्षेत्रे दीक्षान्त समारोहे भागं भजितवान्। भो ज्ञान विज्ञान पिपासवः ज्ञान विज्ञान अंशे अद्य अस्माभिः सह संवादाय समुपस्थिताः सन्ति पाणिनि संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर विजय कुमार मेनन महोदयाः। संवादं साधयति अस्माकं सहयोगिनी निधि तिवारी। प्रियाः श्रोतारः, अद्य संस्कृत साप्ताहिकी इति कार्यक्रमस्य ज्ञान विज्ञान उपक्रमे अस्माभिः सह संवादाय उपस्थिताः वर्तन्ते उज्जैन्याः महर्षि पाणिनि संस्कृत एवं वैदिक विश्वविद्यालयस्य कुलपति महाभागाः विजय कुमार मेनन महाभागाः। आकाशवाणी पक्षतः स्वागतमस्ति, अभिनन्दनं च व्याहरामि। धन्यवादाः। भवतां कार्यक्रमाय मम पक्षतः शुभकामनाः अभिनन्दनानि च। अस्तु महाभागाः। आचार्याः, मम प्रथमः प्रश्नो अयं वर्तते यत् भवतां दृष्ट्या संस्कृतस्य प्रसाराय संवर्धनाय च कानि कानि कार्याणि विहितव्यानि इति प्रख्यापयन्तु कृपया। अयं प्रश्नः अद्यतनकाले अत्यन्तं महत्त्वपूर्णः प्रश्नः अस्ति। संस्कृतस्य प्रचारः सद्य भारते द्विधा प्रचलति। एकं तु औपचारिकशिक्षणमाध्यमेन चलति, अपरं तु अनौपचारिक सामाजिकसंस्थाभिः प्रचाल्यते। तत्र प्रथमं तावत् इदानीं विद्यालयेषु, महाविद्यालयेषु, विश्वविद्यालयेषु संस्कृतस्य अध्ययनम् इदानीं चलति। तद्विहाय भारते संस्कृतभारती, लोकभाषाप्रचारसमिति इत्यादि संस्थाभिः द्वारा भारतस्य ग्रामे ग्रामे अनौपचारिकरूपेणापि तानि कार्याणि चलन्ति। इदानीं विहितव्यानि कार्याणि इत्युक्ते तत्र संस्कृत अध्ययन अध्यापनक्षेत्रे नवीन उपक्रमाः अपि आरब्धव्याः भवन्ति। कारणं बहुभ्यः कालेभ्यः वर्षेभ्यः संस्कृत अध्ययनं भाषाकेन्द्रितम् इति तु कदाचित् न भवति। भाषाभ्यासं विना तत्रत्य विषयाणाम् अभ्यासः कदाचित् भवति, परन्तु भाषाभ्यासः तु न भवति। तेन कारणेन संस्कृते विद्यमानानां बहूनां विषयाणां नवीनतया अध्ययनं, नवीनकालानुसृतरीत्या वाचनं च न भवति। छात्राः संस्कृतभाषायां प्रभुत्वं न सम्पादयन्ति इति कृत्वा अप्रकाशितग्रन्थानां पठने वा, अध्ययने वा, सम्पादने वा, तस्य प्रचारे वा किञ्चित् न्यूनताम् अनुभवन्ति। तर्हि प्रथमं कार्यं संस्कृत अध्ययनक्षेत्रे, अध्यापनक्षेत्रे भाषाशिक्षणम् इति प्राथमिकः प्रयासः भवेत्। यः छात्रः दशमकक्षापर्यन्तं पठति सः संस्कृतेन स्वान् भावान् आविष्कर्तुं सरलतया शक्नुयात् इति प्रथमं लक्ष्यं भवति। द्वितीयं लक्ष्यं तस्य आधारेण शास्त्रशिक्षणस्य व्यवस्थाः भवेयुः। शास्त्रशिक्षणस्य आरम्भतः तत्र कस्यापि विषयस्य मुख्यांशानाम् अध्ययनं भाषाशिक्षणानन्तरं भवेयुः। तादृशी व्यवस्था इदानीं भवेदिति राष्ट्रियशिक्षानीतौ अपि सा सूचना अस्ति।
तस्य एवमस्ति सरलमानकसंस्कृतम् इति एकः विषयः। अपरं तु संस्कृतं संस्कृतमाध्यमेन इति द्वितीयविषयः। संस्कृत थ्रू संस्कृत STS इति एकः विषयः। द्वितीयः विषयः सिम्पल स्टैंडर्ड संस्कृत इत्युक्ते SSS इति। अद्य कर्तव्यकार्यं किमस्ति इति STS अनन्तरं SSS इति मुख्यतया अहं पश्यामि। अस्तु आचार्य, इदानीं मम द्वितीयः प्रश्नो अयं वर्तते यत् संस्कृतसम्बद्धेषु विश्वविद्यालयेषु अथवा महाविद्यालयेषु नवीनशिक्षानीतेः का भूमिका विद्यते? कृपया प्रतिपादयन्तु। नवीनशिक्षानीति इति संस्कृतक्षेत्रे उत्साहवर्धकं कार्यमस्ति। एतावत्पर्यन्तं भारतीयज्ञानपरम्परा इति विषये महती चर्चा न जाता आसीत्। इदानीं राष्ट्रियशिक्षानीतौ मुख्यतः भारतस्य सांस्कृतिक क्षेत्रे विद्यमानानां विषयाणां पुनरध्ययनं तत्र पुनःसंशोधनम् इति विषयः आगतः अस्ति। तत्र भारतीय ज्ञानपरम्परा इंडियन नॉलेज सिस्टम IKS इति मुख्यतः इदानीम् एक केन्द्रस्यापि आरम्भः जातः। राष्ट्रियशिक्षानीतौ भारतीयज्ञानपरम्परायाः उल्लेखेन अत्यन्तमहत्त्वपूर्णः भागः संस्कृतविश्वविद्यालयानां, संस्कृतमहाविद्यालयानां, संस्कृतविभागानां भवति। किमर्थमिति चेत् भारतीयज्ञानपरम्परा पूर्णतः संस्कृतभाषाधारितः विषयः। तत्र द्विधा भवति, एकं तु फॉर्मल ज्ञानम्, अपरं तु इन्फॉर्मल ज्ञानम् इति भारतीयज्ञानपरम्परायाः भागद्वयम्। फॉर्मल ज्ञानम् इति अस्माकं पूर्णतः संस्कृताधारितम् अस्ति। इन्फॉर्मल इति ग्रामेषु प्रचाल्यमानः विषयः, परम्परया आगतः विषयः इत्यादिकं सर्वं भवति। तर्हि भारतीयज्ञानपरम्परायाः प्रचारः विकासः संस्कृतद्वारा एव भवति। तर्हि राष्ट्रियशिक्षानीतिद्वारा संस्कृत अध्ययन अध्यापनक्षेत्रे एकः नवीनः मार्गः उद्घाटितः। अत्र उद्घाटितः अस्ति इति एकः विषयः। द्वितीयः विषयः इंटरडिसिप्लिनरी रिसर्च इति प्रामुख्यं भवति। इंटरडिसिप्लिनरी रिसर्च इत्युक्ते भारतीय ज्ञानपरम्परा, तत्र विद्यमानाः विषयाः, तेषाम् आधुनिककालानुसारं तत्र संशोधनं, तदनन्तरम् इदानीम् आधुनिकसमाजे तस्य कथं विनियोगः भवेत्, प्रयोजनं भवति, विनियोजनं भवति इति विषये संशोधनं भवति। एतत् सर्वं राष्ट्रियशिक्षानीतिद्वारा संस्कृतक्षेत्रे नवोन्मेषं कारयति इति अहं पश्यामि। अस्तु आचार्य, शोभनम्। आकाशवाणी माध्यमेन साप्ताहिकी इति उपक्रमद्वारा संस्कृतवार्ताः, संस्कृतविदुषां साक्षात्कारः, अन्यविषयेषु प्रचारः इत्यादिकम् अत्यन्तं शोभनमस्ति। एतेन संस्कृतप्रचारक्षेत्रे उत्साहः वर्धेत इत्यत्र संशयः नास्ति। भवताम् आकाशवाणी कार्यकर्तॄणाम् अयम् उपक्रमः भारतीय संस्कृति विकासाय, प्रचाराय, रक्षणाय च बहु उपकारकः भवति इति अहं पश्यामि। तेन कारणेन सर्वेभ्यः भवद्भ्यः एतत् संस्कृतसप्ताही कार्यकर्तृभ्यः सर्वेभ्यः मम पक्षतः अभिनन्दनानि, शुभकामनाः च। धन्यवादः। नमो नमः आचार्य। श्रुताः अनेके विषयाः अस्माभिः छात्रवत्सलैः प्रोफेसर विजय कुमार मेनन महोदयैः। श्रोतारः सम्प्रति संस्कृतसम्बद्धाः वार्ताः श्रावयति अस्माकं सहयोगिनी ऋचा झा। वेव्स इत्येतस्य 27तमस्य त्रिदिवसीय भारतीय सम्मेलनस्य आयोजनम् अस्मिन् वर्षे डिसेम्बर मासस्य प्रथमदिवसात् तृतीयदिवसं यावत् भविष्यति। अस्य आयोजनं वेव्स दिल्ली विश्वविद्यालय सम्बद्ध दक्षिण परिसरयोः संयुक्त तत्त्वावधाने भविष्यति। अस्य सम्मेलनस्य विषयो वर्तते वैदिक परम्परायां मनुष्यः, प्रकृतिः च आधुनिक परिप्रेक्ष्ये। अस्य सम्मेलनस्य अत्यधिक सूचनायै www.waves-india.com इति अन्तर्जालपटलं पश्यन्तु।
हरियाणायाः महर्षि वाल्मीकि संस्कृत विश्वविद्यालयस्य महर्षि वाल्मीकि शोधपीठद्वारा द्विदिवसीया अन्ताराष्ट्रिय संगोष्ठी आयोजयिष्यते। इयं संगोष्ठी अस्मिन् अक्टूबर मासे 26-27 दिनांकयोः भविष्यति। अस्याः संगोष्ठ्याः विषयो वर्तते महर्षि वाल्मीकेः जीवनदर्शनं योगवासिष्ठस्य परिप्रेक्ष्ये। नवदिल्ल्याः श्रीलाल बहादुर राष्ट्रिय संस्कृत विश्वविद्यालयस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य च संयुक्त तत्त्वावधाने द्विदिवसीय अन्ताराष्ट्रिय सम्मेलनस्य आयोजनं भविष्यति। सम्मेलनमिदं अस्य अक्टूबर मासस्य 30-31 दिनांकयोः भविष्यति। अस्य सम्मेलनस्य विषयो वर्तते संस्कृत विश्वविद्यालय पुस्तकालययोः परिप्रेक्ष्ये ज्ञान सर्जन संचार संरक्षणेषु नवोन्मेषः। संस्कृत साप्ताहिकी कार्यक्रमः बालान् कथं विस्मर्तुं शक्नुवन्ति? अतः इदानीं बालानां कृते बालमनोवल्लर्यां शृणुमः कथां श्रावयति अस्माकं सहयोगिनी निधि झा। बालाः, अद्य अहम् एकां कथां श्रावयामि। एकं वनमस्ति। तत्र एकः सिंहः निवसति। सः अतीव क्रूरः। सः प्रतिदिनं एकं मृगं खादति। एकदा तत्र एकः शृगालः आगच्छति। सः अतीव चतुरः। सः सिंहं पश्यति, भीतः च भवति। सिंहः शृगालस्य समीपम् आगच्छति, तं खादितुं तत्परः भवति। तदा शृगालः रोदनं करोति। सिंहः शृगालं पृच्छति, भवान् किमर्थं रोदनं करोति? शृगालः वदति, श्रीमन्, वने एकः अन्यः सिंहः अस्ति। सः मम पुत्रान् खादितवान्, अतः अहं रोदनं करोमि। सिंहः पृच्छति, सः अन्यः सिंहः कुत्र अस्ति? शृगालः वदति, समीपे एकः कूपः अस्ति। सः तत्र निवासं करोति। सिंहः वदति, अहं तत्र गत्वा पश्यामि, तं सिंहं मारयामि। शृगालः वदति, श्रीमन्, आगच्छतु, अहं तं दर्शयामि। शृगालः सिंहं कूपस्य समीपं नयति, कूपजलं दर्शयति। सिंहः तत्र स्वप्रतिबिम्बं पश्यति। सः कोपेन गर्जनं करोति। कूपात् प्रतिध्वनिः भवति। तम् अन्यः सिंहः इति चिन्तयति। कुपितः सिंहः कूपे कूर्दनं करोति। सः तत्र एव मृतः भवति। एवं शृगालः स्वचातुर्येण आत्मरक्षणं करोति। एक भारत श्रेष्ठ भारत अंशे संस्कृत हिंदी उड़िया भाषासु श्राव्यन्ते सहयोगिन्या मुदिता वेतालेन। प्रथमं वाक्यमस्ति अधुना कः मासः चलति। पहला वाक्य है आजकल कौन सा माह है। उड़िया में आजिकाली केउ मास चालीछि। द्वितीयं वाक्यमस्ति अधुना आश्विन मासः प्रचलति। दूसरा वाक्य है आजकल आश्विन का महीना चल रहा है। उड़िया में आजिकाली आशिवन मास चालीछि। तृतीयं वाक्यमस्ति आश्विन मासे किम पर्व परिपाल्यते। तीसरा वाक्य है आश्विन मास में कौन सा पर्व मनाया जाता है। उड़िया में आशिवन मासरे केउ पर्व पालन हुए। चतुर्थम वाक्यमस्ति आश्विन मासे विजयादशमी पर्व परिपाल्यते। चौथा वाक्य है आश्विन मास में विजयादशमी पर्व मनाया जाता है। उड़िया में आशिवन मासरे विजयादशमी पालन हुए। धन्यवादाः। जानीमः वयम् इदानीं नवरात्र पर्वणः समयः वर्तते। अस्यानन्तरं विजयादशमी भविष्यति। तस्यैव विषये इदानीं श्रुतम् अस्माभिः। समागता अस्ति अवसानवेला। अयि सुहृद्वर्याः, प्रियाः श्रोतारः, भवन्तः कार्यक्रमस्य सम्बद्धान् अनुभवान् अस्मभ्यं ईमेल माध्यमेन प्रेषयितुम् अर्हन्ति। अस्माकम् ईमेल सङ्केतः वर्तते sanskritasaptahiki@gmail.com sanskritasaptahiki@gmail.com संस्कृत साप्ताहिकी @gmail.com। आगामिनि सप्ताहे अस्मिन् एव समये नूतनम् अङ्कम् आदाय पुनः उपस्थापयिष्यामः। तावत् पर्यन्तं सर्वेभ्यः सादरम् अभिवादनम्। शुभं मङ्गलम्।